गणेशपुराणम् उपासनाखण्ड एकषष्टितमोऽध्यायः। संकष्टचतुर्थीव्रतमहिमा चन्द्रस्य शापानुग्रहश्च दूर्वायोर्माहात्म्यम्। ब्रह्मोवाच एकदाहं गतो राजन् कैलासं गिरीशालयम् उपविष्ट सभामध्ये पश्यन्नारदमागतम्। तेन पूर्वं फलं चैकं शङ्कराय निवेदितं ययाचे गणपदस्तु कुमारोऽपि च शम्भवे। कस्मै देयं फलमिदम् अपृच्छ शङ्करोऽपि माम्। अहं प्रोवाच बलाय कुमारायेति तं तदा। दत्तं शिवेन तस्मै तच्चुक्रोध च गजाननः। ततो ब्रह्मा स्वभवनं गत्वा स्रष्टुमियेष सः। ततो विघ्नकरो विघ्नं चकार परमाद्भुतम्। उग्ररूपं समास्थाय भीषयामास मां तदा। मयि भ्रान्तेत सविधोर्दृष्ट्वा क्रूरतरं तु तम्। अहसत्परं चन्द्र स्वगणैर्द्विरदानामम्। अहसत्परं चन्द्र स्वगणैर्द्विरदानमम्। ततः परमक्रुद्धोऽसावशपत्तं विभुं तदा। अदर्शनीयत्रैलोक्ये मद्वन्यात्मं भविष्यसि। कदाचित् केन दृष्टः स महापातकवान् भवेत्। एवं शप्त्वा गतो देवो निजधाम गणैर्वृतः। चन्द्रस्तु मलिनो दीनो लीनश्चिन्तामये हृदे। अणिमादिगुणोपेते जगत्कारणकारणे। कथमाचरितं दौष्ट्यम् अज्ञानात् बालवन्मया। अदर्शनीय सर्वेषां विवर्णो मलिनो भवम्। कथं सुरूपो वन्द्यश्च कलाभिसुरतोषकः। एतस्मिन्नन्तरे देवैः श्रुतशापो महान्विधोः। तत्रेयुर्वह्ने शक्राद्या यत्रास्ते सो गजाननः। विजिज्ञपो सुरोधास्ते विजिज्ञपो सुरोधास्ते विजिज्ञपो सुरोघास्ते विघ्नकारणकारिणे। देवाऊचुः त्वं देवदेव जगतामसि वन्दनीय। त्वं पासि हंसि विदधासि यथेष्टमीश। त्वं निर्गुणोऽपि गुणकृत् गुणिनां त्रिदीश। त्वामेव देव शरणं वयमद्य याताः। पाहीश नोऽखिल जगत् तव शापभीतं। चन्द्रे पराधिनि कथं पतितं सुकष्टम्। तस्मात् वयं च जगदीश च जगच्च चन्द्रः। शर्माप्नुयाम भुवनेश तथा विधेहि। कष्टे निपतितं विश्वम् अदृश्ये शशिनि प्रभो। अनुग्रहं च चन्द्रेऽस्मिन् त्रैलोक्ये कर्तुमर्हसि। नाज्ञासीद्यस्य ते रूपं महिमानं श्रुतित्रयं। सक्कस्य स्तवनीयस्यां तथापि स्तूयवेऽखिलैः। कृतकृत्या वयं तेद्य दर्शनाद् भाषणादपि। शरणं ते प्रपन्ना स्म प्रपन्नार्तिहराव्यः। इति तद्वचनं श्रुत्वा जगादद्वीरदाननः
सुप्रसन्नस्थवैस्तेषां धर्मकामार्थमोक्षदः। विकटोवाच प्रसन्नाहं सुरास्तुत्या वृणुध्वं वाञ्छितं महत् असाध्यमपि वो दद्यां त्रिषु लोकेषु यद्भवेत्। देवाऊचुः सुधाकरेऽनुग्रहं ते सर्वम् ईहामहे वयम् अनुगृहीते तस्मिंस्तु सर्वेषां नो ग्रहो भवेत्। गणेशोवाच एकाब्दं वा तदर्धं वा तदर्धार्धमथापि वा अदर्शनीयोऽस्तु शशि ब्रूतान्यं वा वरं सुराः। ततस्ते दण्डवत्सर्वे प्रणेमोर्द्वीरधाननम् उवाच प्रणतांस्तांस्तु विकटो भावपूर्वकम् अप्रमाणं कथमहो वचनं कर्तुमुद्यतः शरणं च प्रपन्नानां न त्यागं कर्तुमुत्सहे। मेरुश्चलेत् पतेत् सूर्यो वह्निशीतो भवेद्यदि मर्यादामुत्सृजेत् सिन्धुर्वचो मे नानृतं भवेत्। अथापि गूढतो वाक्यं शृणुध्वं सुरसत्तमः भाद्रशुक्लचतुर्थ्यां यो ज्ञानतो ज्ञानतोऽपि वा अभिशापे भवेच्चन्द्रदर्शनात् भृशदुःखभाक् इति तद्वचनं श्रुत्वा देवा मुमुदीरेऽखिलाः। ओमिति प्रणिपत्योचुः पुष्पवृष्टिं च चिक्षिपुः तदनुज्ञां गृहीत्वेयोर्देवाश्चन्द्रमसम्प्रति। तमोचुस्त्वं मूढतरो यो हसद्वीरधाननम् त्रैलोक्यं सङ्कटे क्षिप्तं त्वया श्रेष्ठापराधिना। त्रैलोक्यनायके देवे जगत्त्रये विधायिनी अव्यये निर्गुणे नित्ये परब्रह्मस्वरूपिणी। गजाननेऽखिलगुरावपराधं यथोचरः एवं नियमितं तेन सर्वलोकहितेप्सुना। अस्माभिः परमक्लेशात् प्रसन्नोऽसौ कृतो विभुः भाद्रपदचतुर्थ्यां त्वं न द्रष्टव्ये कदाचन। त्वं चापि शरणं याहि देवदेवं गजाननम् तत्प्रसादाच्छुद्धतनुः परां ख्यातिमवाप्स्यसि। इति चन्द्रो वचः श्रुत्वा देवानां हितमात्मनः जगाम शरणं देवं शरणागतवत्सलं। गजाननं सुरेशानं महेशानादिवन्दितं जजाप परमं मन्त्रम् एकाक्षरमघापहम्। विधुरिन्दोपदिष्टं स परमेण समाधिना 10-12 वर्षाणि तपस्तेप्येषु दारुणम्। गङ्गाया दक्षिणे तीरे सर्वसिद्धिप्रदायिनी। ततः प्रसन्नो भगवान् पुरोयातो गजाननः रक्तमाल्याम्बरधरो रक्तचन्दनचर्चितः चतुर्भुजो महाकायः सिन्दूरारुणविग्रहः प्रभया भासयन् लोकान् कोटिसूर्याधिकप्रभाः। तेजस्समूहं दृष्ट्वा तं प्रचकम्पे भृशं शशि। परमं धैर्यमास्थाय कृताञ्जलि पुरः तर्कयामास मनसा प्रायोऽयं द्विरदाननः।
वरं दातुमिहायात इति मत्वा न नामतम् तुष्टव परया भक्त्या देवदेवं गजाननं चन्द्रोवाच नमामि देवं द्विरदाननं तं यः सर्वविघ्नं हरते जनानां धर्मार्थकामां स्तनुते किलामां तस्मै नमो विघ्नविनाशनाय कृपानिधे ब्रह्ममयाय देव विश्वात्मने विश्वविधानदक्ष विश्वस्य बीजाय जगन्मयाय त्रैलोक्यसंहार कृते नमस्ते त्रयीमयायाखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सत्याय च नित्यबुद्धे नित्यं निरीहाय नमोऽस्तु नित्यम् अज्ञानदोषेण कृतोऽपराधस्तं क्षन्तुमर्होसि दयाकरस्त्वम् तवापि दोष शरणागतस्य त्यागे महात्मन् कुरु मेऽनुकम्पाम् ब्रह्मोवाच इति तद्वचनं श्रुत्वा सुप्रसन्नो गजाननः तस्मै वरान् ददौ देवः स्तुत्या नत्यासुतोषितः यथा पूर्वं स्थितं रूपं तथा तत्ते भविष्यति भाद्रशुक्लचतुर्थ्यां त्वां यो नरः सम्प्रपश्यति तस्याभिशापो नूनं स्यात् पापं हानिश्च मूर्खता तस्यामर्शनीयोऽसि यदुक्तं मे सुरैः सह कृष्णपक्षे चतुर्थ्यां तु व्रतं यत्क्रियते नरैः तवोदयेऽहं पूज्यस्त्वं पूजनीये प्रयत्नतः दर्शनीये प्रयत्नेन विपरीते व्रतं वृथा ललाटे कलया तिष्ठ मम प्रीतिकरशशिन् प्रतिमासं द्वितीयायां नमस्यश्च भविष्यसि एवं लब्धवरश्चन्द्रो यथा पूर्वोऽभवत् तदा स्थापयामास वरद मूर्तिदेवर्षिभिः सह भालचन्द्रेति नामास्य चक्रुस्ते मुनयः प्रासादं कारयामास काञ्चनं रत्नसंयुतम् उपचारे षोडशभिः पूजयायास सादरम् पूजयित्वा सुरा सर्वे मुनयश्च वरान् ददुः सिद्धिक्षेत्रमिदं लोके विख्यातं तु भविष्यति अनुष्ठानवतामत्र सर्वसिद्धिकरं भवेत् ततस्ते देवमुनयो नत्वा तं द्विरदाननं ययो प्रसन्नमनसः स्वं स्वं स्थानं मुदायुताः यातेषु देवमुनिषु देवोऽपि पिदधेवपुः अन्तरिते बालचन्द्रे चन्द्रो हृष्टमना इव स्वं धाम प्रतिपेदे वै स्वं धाम प्रययौ तदा स्वं धाम प्रतिपेदे वै स्वं धाम प्रययौ तदा इति श्रीगणेशपुराणोपासनाखण्डे चन्द्रशापानुग्रहवर्णनं नामैकषष्टितमोऽध्यायः।